चातकस्य खलु चञ्चु सम्पुटे नोपतन्ति किल वारिबिन्दवः सागरीकृतमहीतलस्य किं दोष एष जलधस्य दीयते दोष एष जलधस्य दीयते। श्लोकोयम् अस्मान् सूचयति यत् चातकस्य चञ्चुसम्पुटे वारिबिन्दवः न पतन्ति। तत्र कस्य दोषः? चातकस्य? यतो हि चातकेन स्वकीयं यत् चञ्चुसम्पुटं तत्तु उद्घाटितमेव आसीत्। तर्हि किम् एषः दोषः? मेघस्य? मेघेन तु सम्पूर्णं महीतलं सागरीकृतं, मेघस्तु वर्षितः, वृष्टिं कृतवान् खलु, न मेघस्य दोषः। दोषः भाग्यस्य, किन्तु अनवलोकितं भाग्यं वयं न जानीमः, अतः भाग्यस्य दोषः इति कृत्वा चञ्चु उद्घाटनम् एव न करोति इति तु महान् दोषः तस्य चातकस्य। अतः यत्ने कृते यदि न सिद्ध्यति तदा भाग्यस्य दोषः इति, तदपि भूरिकृतपरिश्रमेण तद्भाग्यमपि भगवत्कृपया कदाचित् सफलं भवति। श्लोकः मह्यं रोचते इति कृत्वा अहम् उक्तवान्। अत्र न किमपि तथाविधं सविशेषं कारणं प्रसङ्गं वा अनुलक्ष्य उक्तः, किन्तु रोचते इति कृत्वा उक्तः। पुनरेकवारं वदामि, चातकस्य खलु चञ्चु सम्पुटे नोपतन्ति किल वारिबिन्दवः सागरीकृतमहीतलस्य किं दोष एष जलदस्य दीयते।